तदा वदतु। इदानीं मम ध्वनिः श्रूयते वा? श्रूयते श्रूयते। इदानीं रिकार्डिङ्ग् प्रारम्भम् अभवत्। प्रारम्भं करोतु महोदय। अद्य संस्कृतसप्ताहस्य चतुर्थदिवसकार्यक्रमः आरम्भं करोमि। प्रार्थना श्रीमती के ज्योतिभगिनीम् आह्वयामि प्रार्थना कर्तुम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि सम्यक् वन्दे संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। नमो नमः। धन्यवादः भगिनी। इदानीम् अहं श्री वो रामाराव महोदयम् आह्वयामि वैयक्तिकगीतं गातुम्। ओ रामाराव महोदय। सर्वेषां कृते नमस्कारः महोदय। हरि ओम्। सर्वेषां कृते नमस्कारः। आरम्भं करोतु। सुरससुबोधा विश्वमनोज्ञा ललितारुद्या सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरल मधुर मंजुला नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना व्यास विरचित गणेश लिखित महाभारते पुण्यकथा कौरव पांडव संग्रामधिता नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना कुरुक्षेत्रे समरांगन गीता विश्ववंदिता भगवद्गीता अमृत मधुर कर्म दीपिका नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना कविकुल गुरु नवरसोन्मेषका ऋतु रघुकुमार कविता विक्रम शकुंतल मालविका
नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना सुरससुबोधा विश्वमनोज ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। सर्वेषां कृते धन्यवादान् समर्पयामि। एतत् अवकाशं मम कृते दत्तवन्तः तेभ्यः मम धन्यवादान् समर्पयामि। धन्यवादः महोदयः, सम्यक् उक्तवान्। संस्कृतभाषा सरला भाषा, नैव क्लिष्टा न च कठिना। अद्य अस्ति बालकेन्द्रं। बालकेन्द्रं विषये प्रथमम् अहं सुन्दरी महोदय प्रमुख बालकेन्द्रं विशाखपट्टनम् आह्वयामि। नमस्कारः बालकेन्द्रविषये सर्वेभ्यः नमस्कारः महोदय, सर्वेभ्यः नमस्कारः। प्रथमम् अहं सुभाषितद्वयं पठामि। धत्ते भरं कुसुमपत्रफलावलीनां घर्मव्यधां वहति शीतभवामृजं च यो देहमर्पयति चान्यसुखस्य हेतो तस्यैव धान्य क्षम्यतां तस्मै वदान्य गुरवे तरवे नमोस्तु। विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं नहि। धन्यवादः। अद्य अहं बालकेन्द्रविषये किञ्चित् रामाराव म्यूट् करोतु, रामाराव म्यूट् करोतु। हरि ओम्। म्यूट् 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 स्थापयतु। किञ्चित् वदामि। సుందరి భగిని కొంచెం కెమెరా మొహం వైపు పెట్టండి, మొహం కనిపించట్లేదు. ఓకే ఓకే ఇప్పుడు अस्तु अस्तु धन्यवादः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। प्राचीनकाले अस्माकं देशस्य भाषा संस्कृतमेव आसीत्। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति। इयं भाषा भाषाणां जननी अस्ति। इयं भाषा अतीव मधुरा सरला च अस्ति। इयं भाषा बालानां कृते पाठयितुं बहु आवश्यकं। किमर्थम् इत्युक्ते तेषां बालानां भाषायाः ज्ञानस्य चिन्तनस्य च वर्धनं भवति। इत्युक्ते सर्वतोमुखाभिवृद्धिः भवति। अस्माकं श्रुतिः स्मृतिः पुराणम् उपनिषत् दर्शनम् अन्यानि च शास्त्राणि संस्कृतमेव लिखितानि सन्ति। संस्कृतं पठनेन बालबालिकाः भविष्यत्काले उत्तमपौराः सज्जनाः च भवन्ति। अतः इयं भाषा बालानां कृते पठनं पाठनम् अनिवार्यम्। एवं कार्यं कर्तुं
संस्कृतभारत्याः संस्कृतभारती जनाः सर्वत्र बालकेन्द्रान् चालयन्ति। प्रति बालकेन्द्रे प्रायः 20 बालबालिकाः सन्ति। वयं बालकेन्द्रशिक्षिकाः बालानां कृते ध्येयमन्त्रं, प्रार्थनाश्लोकान्, लघुगीतानि, वाक्यानां निर्माणं, संख्याक्रीडा, पदक्रीडा, सुभाषितानि, स्वपरिचयं, वस्तूनां नामानि इत्यादि शिक्षणं दद्मः। एतत् शिक्षणं दातुं श्रीमत्याः उपद्रष्ट अरुणा महोदयायाः अस्माकं शिक्षिकानां कृते श्रीमत्याः उपद्रष्ट अरुणा महोदयायाः पर्यवेक्षणेन प्रशिक्षणं प्रदत्तम् अस्माकं शिक्षिकाणां कृते। एतत् शिक्षणम् अन्तर्जालमाध्यमेन किరణ్ भट्ट महोदयः, नन्दन भट्ट महोदयः, कुमार बागैवाडी मठ महोदयः, चंद्रशेखर महोदयः सम्यक् पाठितवन्तः। ते बहूनि पीपीटी अपि बालाय दर्शयितुं पीपीटी अपि दत्तवन्तः। एतानि वाक्यानि वक्तुं अवकाशं दत्तवद्भ्यः भवद्भ्यः सर्वेभ्यः मम धन्यवादाः। जयतु भारतं, जयतु संस्कृतं, वन्दे संस्कृतमातरम्। धन्यवादः भगिनी। क्षम्यतां महोदय, किञ्चित् दोषः अपि अस्ति चेत् क्षम्यताम्। एवं मा वक्तव्यं चिन्ता मास्तु, वक्तव्यं तावदेव पर्याप्तम्। धन्यवादः। इदानीं दाक्षायणी भगिनीम् आह्वयामि। बालकेन्द्रम् उद्घोषणं नमः सर्वेभ्यः। हरिः ओम्। अत्र उपस्थित सर्वेभ्यः मम सादरप्रणामाः व्याहरामि। सर्वेषां कृते संस्कृतसप्ताह मम नाम द्राक्षायणी। अहं पैडा डिग्री कलाशालायां संस्कृत अध्यापिका रूपेण कार्यं कृतवती। अधुना आन्ध्रविश्वविद्यालये तत्त्वविभागे दर्शनशास्त्रे परिशोधनं कुर्वन्ती अस्मि। भारतस्य प्रतिष्ठेत्रे संस्कृतं संस्कृतिः तथा इति प्राचीनैः उक्तम्। अतः सर्वैरपि भारतस्य प्रतिष्ठाभूतं संस्कृतम् अवश्यं पोषणीयम्। संस्कृतभाषा भारतीयभाषाणां जननी। वेदोपनिषदादयः, गीताब्रह्मसूत्रादयः, इतिहासपुराणादयः, स्मृतिशास्त्रादयः च सर्वे संस्कृतभाषायामेव सन्ति। अतः एव संस्कृतं विषये एवं वचनं श्रूयते, भाषासु मुख्या मधुरा गीर्वाणभारती इति। संस्कृतभारती संस्था संस्कृतप्रचारे अति उत्तमकार्यं करोति। हरि ओम्। भवतः वाय्स् न श्रूयते। हरि ओम्। श्रूयते भो, श्रूयते। भवान् एकवारम् एग्जिट् कृत्वा पुनः जायिन् करोतु। श्रूयते। सम्यक् आगच्छति। सम्यक् आगच्छति वा महोदय?
वदतु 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 मध्ये मा वदतु भो मध्ये। बालकेन्द्रविषये इतः पूर्वम् अहं 2 वर्षतः बालकेन्द्रं मम गृहे नागेश्वरराव महोदयस्य प्रेरणेन चालितवती। सर्वे बालबालिकाः मम गृहम् आगत्य अटितवन्तः। ఎవరో మాట్లాడుతున్నారు కొంచెం రామారావు కట్టేయాలి నువ్వు మ్యూట్ చేయి మాటలన్నీ వినిపించేస్తున్నాయి म्यूट करोतु म्यूट करोतु म्यूट करो महोदय म्यूट करोतु अहं 2 वर्षतः बालकेन्द्र मम गृहे नागेश्वरराव महोदयस्य प्रेरणेन चालितवती। सर्वे बालबालिकाः मम गृहम् आगत्य पठितवन्तः। अधुना 1 मासतः अन्तर्जालमाध्यमेन बालकेन्द्रं चालयन्ती अस्मि। प्रथमस्तरीयः बालकान् मम कृते अरुणा भगिनी दत्तवन्तः। तेषां स्पन्दनं बहु उत्तमम् अस्ति। बालानां मातापितरमपि आनन्दम् अनुभवतः। तेषां लघु लघु गीतानि सम्भाषणानि परिचयवाक्यानि सर्वाणि श्रुत्वा अहमपि बहून् विषयान् ज्ञातवती। बालबालिकानां पाठनेन यादृशम् आनन्दं प्राप्तवती तादृशम् आनन्दं कलाशालायां युवानां पाठनेन अपि अहं न प्राप्तवती इति उक्तवन्तः। शिशुदशायामेव एतादृश संस्कृतशिक्षणं बालकेषु सुसंस्कारं नूतन उत्साहं विज्ञानं जनयति इति मम अभिप्रायः। एवमेव 1 वर्षपर्यन्तं बालकेन्द्रं चालयामः चेत् ते बालाः अवश्यमेव संस्कृतेन भाषणं कर्तुं समर्थाः भवन्ति इति मम दृढविश्वासः अस्ति। एतादृश अवकाशं मां दत्तवत्याः संस्कृतभारत्याः कृते मम धन्यवादाः। पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि जयतु संस्कृतं जयतु मनुकुलं जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं जयतु जयतु मनुकुलं। धन्यवादः। एकं मम विद्यार्थी मम नाम जय भानुमूर्ति। हलो हलो मास्तु हरि ओम वदतु हलो हलो मास्तु हरि ओम वदतु टाटा गुड बाय मास्तु राम राम वदतु टाटा गुड बाय मास्तु राम राम वदतु रईस रईस मास्तु वन्नम वन्नम वदतु रईस रईस मास्तु वन्नम वदतु मम्मी डैडी मास्तु जनकः जननी वदतु मम्मी डैडी मास्तु जनकः जननी वदतु थैंक यू मास्तु धन्यवाद वदतु थैंक यू मास्तु धन्यवाद वदतु सॉरी मास्तु क्षमतां वदतु सॉरी मास्तु क्षमतां वदतु संस्कृत मास्तु संस्कृतं वदतु संस्कृत मास्तु संस्कृतं वदतु संस्कृत मास्तु संस्कृतं वदतु। धन्यवादः। इत्यादि अत्यद्भुत आनन्द अवकाशं दत्तवत्याः संस्कृतभारत्याः कृते मम धन्यवादान् समर्पयामि। धन्यवादः। धन्यवादः भगिनी। सम्यक् उक्तवती। धन्यवादः महोदय। इदानीम् अहं श्रीमती के सूर्यकुमारी उपाध्यक्षा विशाखमहानगरम् आह्वयामि बालकेन्द्रं विषये उद्बोधनं कर्तुम्। ओम श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः।
सर्वेषां कृते संस्कृतदिनोत्सव शुभाशयाः। सर्वेषां कृते मम नमस्काराः अपि। मम नाम सूर्यकुमारी। इदानीम् अहं संस्कृतभारत्याः विशाखनगरस्य उपाध्यक्षा अस्मि। भाषायाः अभिवृद्ध्यर्थं मम अभिप्रायः भवद्भिः सह भागं स्वीकर्तुं मम इच्छा। भारतदेशस्य संस्कृतिः संस्कृतभाषायाम् अस्ति। संस्कृतभाषा सरलं वा कष्टतरं वा इति चिन्तनं न कुर्मः। पठनम् अध्ययनं करोति चेत् एव वयम् अवगच्छन्ति। अहमपि एवमेव चिन्तितवती, परन्तु संस्कृतपठनानन्तरम् अवगच्छति संस्कृतं कियत् कुतूहलं ममकारं भवति इति। अनन्तरं किमर्थं संस्कृतपठनम्? एषा अस्माकं देवभाषा। प्रतिदिनं वयं गृहे दीपप्रज्वलनानन्तरं श्लोकान् पठामः, पूजादिकार्यक्रमाः संस्कृतेन वदामः। अतः शिक्षणं प्राप्नोति चेत् इतोपि सम्यक् जानीमः। अनन्तरं किमर्थम् एषा भाषा? भारतीयसंस्कृतिः सर्वं संस्कृतभाषाद्वारा प्रज्वलति। पूर्वतनकाले सर्वः जनः संस्कृतेन एव भाषणं कृतवन्तः, परन्तु अन्यकारणात् क्रमशः अन्यभाषा स्थानं प्राप्तवती। प्राप्तं न, आक्रमणम् एव। आदौ अहम् उक्तवती संस्कृतं सरलं वा न वा इति। मम अनुभवं वदामि। अहमपि संस्कृतं कष्टम् इति चिन्तितवती। अहं ज्येष्ठा वृद्धा अपि, परन्तु संस्कृताभिमानिनी अस्मि। अतः वर्षत्रयतः अहं किञ्चित् अध्ययनं कुर्वती अस्मि। मम भाग्यवशात् मम मित्राणि श्री महीधर नागेश्वरराव महोदय, श्री मालकोण्डय्य महोदय, आलोक महोदय, अनंत महोदय मम पुत्रः इव। मम भगिनी कृष्णकुमारी, पद्मा अपि मम पुत्री इव बहु प्रोत्साहं कृतवती। गतवर्षे एके कार्यक्रमे 5 निमिषं संस्कृतेन भाषणं करोमि इति मालकोण्डय्य महोदयम् अहं पृष्टवती। सः सद्यः अवकाशं दत्तवान्। सद्यः इत्युक्ते वेण्टने, इमिडियेट्लि सद्यः अवकाशं दत्तवान्। अहं सम्यक् एव भाषणं कृतवती इति मम भावना। एतत् विषयं किमर्थं वदामि इत्युक्ते वर्षद्वयम् अध्ययनं करोति चेत् अपि भाषणं कर्तुं शक्नुमः। अतः संस्कृतं सरलमेव खलु। मातृभाषा तदेव खलु। मातृभाषा अपि वयं कथं जानन्ति? ज्येष्ठान् अनुसरणेन श्रुत्वा एव स्मरामः, वदामः। मातृभाषा अपि एकदिनं वा एकवारं वा श्रुत्वा एव न आगच्छति। संस्कृतम् अपि एवमेव, किञ्चित् शिक्षणम् आवश्यकम्। अतः संस्कृतं कष्टतरम् इति मा चिन्तयन्तु। किमपि भाषायां सामान्य व्याकरणस्य आवश्यकता अस्ति। In any language, fundamental grammar is necessary. अतः पत्रालयद्वारा संस्कृतं 4 पुस्तकानि एव सन्ति। परीक्षाः अपि सन्ति। एतानि पुस्तकानि पठितुं चेत् भाषणं कर्तुं शक्नुमः, संशयं नास्ति। अनन्तरं किमर्थं संस्कृतस्य शिक्षणं? संस्कृते भारतीयता प्रकटयति। संस्कृतम् आलोचनाशक्तिं, स्मरणशक्तिम् अपि अधिकाधिकं ददाति, अधिकाधिकं करिष्यति। एकाग्रता आगच्छति। बाल्यकाले बालकानां बुद्धिविकासः, बलं, शक्तिः अधिकं भवन्ति। अतः निश्चयेन प्रतिपाठशालायां संस्कृतपठनस्य आवश्यकता अस्ति। ज्येष्ठाः
मातापितरौ अपि संस्कृतभाषायां प्रीतिम् इच्छां दर्शनीयम्। बालकेभ्यः प्रोत्साहं दातव्यम्। बाल्ये काले ते झटिति झटिति वदन्ति, स्मरन्ति च। अन्तिमे संस्कृतभाषायां विद्यमानं सूक्तयः सुभाषितानि सर्वः जनः पठनीयम्। अहं पाठशालायां पठितवती, महाविद्यालये पठितवती, अनन्तरं विश्वविद्यालये पठितवती, परन्तु कुत्रापि एतादृशी संस्कृतसुभाषितानि उत सूक्तयः अपि न पठितवती। उदाहरणार्थम् अहम् एकं सुभाषितं वदामि। यथा धेनु सहस्रेषु वत्सो विन्दति मातरं, तथा पुरा कृतं कर्म कर्तारमनुगच्छन्ति। यथा धेनु सहस्रेषु वत्सो विन्दति मातरं, तथा पुरा कृतं कर्म कर्तारमनुगच्छन्ति. Even though the mother cow is among other 1,000 cows, the calf follows its mother only. In the same way, our own sins follow us even in the next birth. एतादृशी सुभाषितं पठनानन्तरं कः पापकार्यं करोति? इतोपि एकं सुभाषितं वदामि। गंगा पापं, शशी तापं, दैन्यं च कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गंगा पापं, शशी तापं, दैन्यं कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति సంతో మహాశయాః. గంగా నది పాపం పోగొడుతుంది, చంద్రుడు చల్లదనాన్ని ఇస్తాడు, కల్పతరువు దైన్యం పోగొట్టి కోరిక తీరుస్తుంది. మరి పాపం తాపం దైన్యం అన్నీ సత్పురుషుల సహవాసం పోగొట్టబడతాయి. అస్తు సర్వేషాం కృతే ధన్యవాదాः. సంస్కృతభారతీ కృతే మమ ధన్యవాదాన్ సమర్పయామి. జయతు సంస్కృతం, జయతు భారతం. ధన్యవాదాः. ధన్యవాదాः భగిని. इदानीं प्रभाकर राज महोदय, प्रभाकर महोदयं सूचयतु. नमः सर्वेभ्यः. अहं मम मित्रं श्रीमान् इन्द्रघट्ट सूर्यनारायणमूर्ति कृते परिचयं करोमि. श्रीमान् इन्द्रघट्ट सूर्यनारायणमूर्तिः जन्म पूर्व गोदावरी जनपदे काकिनाड नगरे 1954 चतुष्पञ्चाशदधिक-नवदशशततमे वत्सरे अभवत्. अस्य पिता लेट् श्रीमान् इन्द्रगण्टि वीरवेङ्कट सत्यनारायणमूर्तिः, अस्य माता श्रीमती राज्यलक्ष्मीः. अय्यस्यन्मूर्ति महोदयस्य प्राथमिक उन्नत विद्याभ्यासमपि इंटर्मीडियट् पर्यन्तं पिठापुरनगरे अभवत्. एषः पिठापुरनगरवासिनः आसीत्. एषः दूरविद्याद्वारा आन्ध्रविश्वविद्यालये स्नातकः नवसप्त्याधिक-नवदशशततमे वर्षे कृतवान्, 1979. मूर्तिमहोदय इग्नू द्वारा 1991 वत्सरे डिप्लोमा इन् मैनेज्मेंट अपि कृतवान्. महोदय 1974 चतुस्सप्ततिः-अधिक-नवदशशततमे वर्षतः 2013 त्रयोदशाधिक-द्विसहस्रवर्षे पर्यन्तं बहवः पृथिव्यवस्थे कोल् इण्डियायाः उपसमस्यासु मध्ये पदवी निर्वहणं कृतवान्. एषः वरीय सतर्कता प्रबन्धक पदवीं कृत्वा 2013 त्रयोदशाधिक-द्विसहस्रवत्सरे डिसेम्बर् मासे पदवी विरमणं कृतवान्. श्रीमूर्तिमहोदयः मालकण्डयमहोदयं 2016 डिसेम्बर् मासे परिचयं कृतवान्. तत् क्षणमारभ्य एषं
एषः संस्कृत अध्ययनम् आरब्धवान्। महोदय 2017-2019 मध्यकाले स्वाध्यायं कृत्वा संस्कृतभारत्याः प्रवेश परिचय शिक्षा परीक्षायां विजयं प्राप्तवान्। गीतासोपानं प्रथम-द्वितीयभागे पठितवान्। मूर्तिमहोदय फेब्रवरी मासे अस्मिन् वत्सरे विशाखनगर अध्यक्षपदवीं स्वीकृत्य बहवः कार्याणि अत्यन्त अद्भुतरूपेण कृतवान्। तस्य कृते मम शुभाशयाः। नमः सर्वेभ्यः, धन्यवादः। सभाये नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सर्वेभ्यः नमः। अद्य विषयः बालकेन्द्रम्। किमर्थं बालकेन्द्रम्? संस्कृतभारती एकः योजनाबद्ध कार्यक्रमेण बालकेन्द्रं निर्वाहयति। बालकेन्द्रस्य आवश्यकं किम्? अद्य अहं संस्कृतं 6 वर्षाधिक समय पश्चात् अहं संस्कृतम् अध्ययनम् आरम्भं कृतवान्। अहं 10 वर्षपर्यन्तं या 20 वर्षपर्यन्तम् अहं जीवित भवेत् तर्हि 20 वर्षपर्यन्तं संस्कृताभिवृद्ध्यर्थम् अहं कार्यं करोमि। परन्तु एकः बालकः 5 वर्ष आयुषि संस्कृतं पठेत् चेत् 90 वर्षपर्यन्तं यदि जीवनं व्यतीतं करोति चेत् प्रायः 70 वर्षपर्यन्तं संस्कृतविषयेन कार्यं कर्तुं सामर्थ्यं प्राप्नोति। एकविषयं संस्कृतभारती मिशन् ध्येयं किम् अस्ति? अहं तत् विषयार्थं शोधनां करोमि चेत् एकः विषयं ज्ञातुं शक्नोमि। भारतदेशस्य सनातनधर्मः संस्कृत भाषा संस्कृति द्वे विषयोपरि स्थिरता प्राप्नोति। सनातनधर्मः 500 वर्षपूर्वं तुरुष्क आक्रमण ब्रिटिश पालन समये विद्याव्यवस्था वक्रीकरणं कारणात् संस्कृतभाषा लुप्तं न भवेत्, परन्तु लघुरूपमात्रेण शेषम् अस्ति। 1969 मध्ये संस्कृतभारती कार्यक्रमः आरब्धं पश्चात् बालकेन्द्रस्य निर्माणम् एकः इम्पार्टेण्ट् विषयः अस्ति। बालकेन्द्रनिर्माणं बाल्यावस्थयोः एव बालानां मनसि संस्कृतविषये आसक्तिः भवेत्। संस्कृतश्लोकं मम गृहे माता प्रथमगुरुः। मम शिशुजीवने
मम माता अनेकानि श्लोकानि पाठितवती। अद्य दिवसे श्लोकानि पद्यानि न प्राप्नुवन्तः शिशुः। संस्कारम् इति शिशुं दातुं मातापितरं न शक्नुवन्तः। स्कूल मध्ये पाठ्यक्रमान् संस्कारविषये, भारतदेश औन्नत्यविषये, देशभक्तजीवनविषये नास्ति। यः विषयः बालकेन्द्रस्य प्रथमविषयं संस्कारकेन्द्रं, द्वितीयविषयं भारतीय संस्कृति संबंध विचाराः, तृतीयविषयः देशभक्तानां जीवनचरितं ज्ञातुं शक्नोति। परीक्षायाः भारः नास्ति, गृहपाठस्य भारः नास्ति, होमवर्क नास्ति, अनौपचारिक शिक्षणं भवेत्। उत्साहेन क्रीडन्तः बालः बालकेन्द्रं गच्छेत् चेत् उत्साहेन क्रीडन्तः। लघुशिशुः संस्कृतं पठेत् चेत् 5 वर्षतः पठेत् चेत् 90 वर्षपर्यन्तं संस्कृतं वदति। विद्यालयेषु भाषासम्बद्धान् सांस्कृतिकान् विषयान्, देशभक्तानां जीवनचरितानि ज्ञातुम् अवकाशः नास्ति, अवसरं न प्राप्नुवन्ति। एषे विषयाः पाठ्यपुस्तकानि न भवन्ति। भवन्ति चेत् अपि अल्पमात्रेण, न्यूनमात्रेण। शिक्षकाः पाठानां सिलेबस् समापने व्यग्राः। तत्कारणेन अल्पमात्रेण विषयानि जे जीवनचरितानि, देशभक्तानां जीवनचरितानि, तत् विषये पाठितुं न शक्नोति। औपचारिक शिक्षाणां कारणेन उपेक्षिताः सन्ति। संस्कृतेन किमर्थं? भारतीय संस्कृति स्तोत्ररूपेण पठन्ति चेत् आसक्ताः भवन्ति। बाल्ये वयसि ग्रहणशक्तिः अधिका। संस्कृतशब्दाः मातृभाषाम् अपि अधिकतया भवन्ति। संस्कृतभाषा सर्वभाषासु माता भवति। तत् अर्थम् अन्यभाषेषु संस्कृतवाता शब्दं मिलित्वा अस्ति। उच्चारणम् अपि शुद्धं भवति। ज्ञातान् विषयान् गृहे निश्चयेन प्रयोगं कुर्वन्ति बालाः। तत्कारणेन गृहजना आसक्ताः, अभिमानिनः, अध्ययनशीलः च भवन्ति। संस्कृतगृहनिर्माणं भवति। संस्कृतगृहनिर्माणं किमर्थं? संस्कृतगृहम् इत्युक्ते गृहे सर्वे संस्कृतभाषायाम् अपि एव वदति। सः संस्कृतगृहनिर्माणं। संस्कृतगृहनिर्माणम् अन्तिमलक्ष्यं नास्ति। संस्कृतगृहनिर्माणं, तत्पश्चात् संस्कृतग्रामनिर्माणं, तत्पश्चात् संस्कृतजनपदनिर्माणं। सर्वे भारतेषु संस्कृतभाषा वक्तुं सर्वेभ्यः शक्नुमः। तत् दिवसे संस्कृतभारती सम्पूर्णविजयं प्राप्नुवन्ति इति मम अभिप्रायः। संस्कृतप्रचारार्थम् उत्तमं साधनं बालकेन्द्रम्। कुत्र बालकेन्द्रं स्थापयितुं शक्नुमः? गृहे। राक्षायणी भगिनी उक्तवती, निजगृहे 20 छात्राणां बालकेन्द्रं स्थापयित्वा पाठयति। मंदिर आंगणे कर्तुं शक्नुमः। विद्यालयेषु विद्यालय पाठशाला अनन्तरं कर्तुं शक्नुमः। क्रीडानिमित्तं पर्याप्तं स्थलं भवेत् चेत् बालकेन्द्रं स्थापयितुं शक्नुमः।
अर्हता वयोमिति 5 वर्षतः 14 वर्षपर्यन्तं बालाः छात्राः सम्मिलितुं शक्नुमः। 30 छात्राः अधिकाधिकं 30 छात्राः एकः क्लास् मध्ये भवेत् चेत् उत्तमम्। स्वरूपं प्रतिदिनं कर्तुं शक्नुमः, पर्यायदिनेषु शक्नुमः, सप्ताहे दिनद्वयं 3 दिनानि भवन्ति चेत् अधिकलाभाः। के विषयाः? प्रथमविषयं ध्येयमन्त्रः, प्रार्थनाश्लोकः, संस्कृतसम्भाषणं, दैनन्दिनश्लोकाः, गीतानि, कथाः, गीतिकाः, क्रीडाः, योगासनं, शान्तिमन्त्रम् इति कार्यक्रमः निश्चितरूपेण संस्कृतभारती निर्णयम् अकुर्वन्। शिक्षिकाः भवेत् चेत् सम्यक् भवेत्, बालानां प्रति संयमनं, सहनशक्तिः अधिकं भवेत्, मातारः बालानां सम्यक् संरक्षणं कर्तुं शक्नुवन्ति। बालकेन्द्रं बालविकसनं, व्यवहारपरिज्ञानं, संस्कृतभाषा मातृभाषा अत्यन्त अभिमानेन वक्तुं शक्नोति। बालानां कृते संस्कृतभारत्याः सञ्चरिता विशिष्टा योजना प्रशिक्षितकार्यकर्तृभिः सायंकाले अथवा विरामदिनेषु संस्कृतं पाठ्यन्ते। बालानां नित्यजीवने संस्कृतभाषायाः विनियोगस्य परिचयः, मातृभूमेः विषये प्रेम आदरादि भावनां विकासः, प्रमाणपत्रीय पाठ्यक्रमसदृशः पाठ्यक्रमः, अत्यन्तम् आधुनिकेन सम्प्रेषणात्मक विधिना नवीन पद्धतिभिः कंठस्थीकरणशैल्याः भिन्नतया सरलरूपेण सहजतया च भाररहितं भाषाशिक्षणं क्रियते। पंचतंत्रकथाभिः सुभाषितैश्चभिः संस्कृतसाहित्यस्य परिचयः, सरलं व्याकरणं, बह्वय कथा, गीतानि, क्रीडाः, हास्यकणिकाश्च छात्रान् सक्रियान् स्थापयन्ति, पाठ्यक्रमस्य स्पष्टं सुग्राह्यं च कुर्वन्ति। सदा छात्राः धाराप्रवाहरूपेण भाषितुं प्रेर्यन्ते। मध्ये आगतानां लघुदोषाणां गणना क्रियते। हरिश्चन्द्रः, राणाप्रतापः, झांसी राणी, विवेकानन्दः, शिवाजी इत्यादीनां महापुरुषाणां कथाः, एकलव्यः, अभिमन्युः, आरुणिः इत्यादीनाम् आदर्शपात्राणां कथाः, शिक्षकाणां प्रत्यक्षपद्धत्या पाठयितुं शिक्षणोपकरणानां च प्रयोगार्थं च समये समये प्रशिक्षणं प्रदास्यते। भाषा सुमुख्या मधुरा दिव्या गीर्वाण भारती, ततोपि काव्यं मधुरं तस्मादपि सुभाषितम्। न चोरहार्यं न राजहार्यं न भ्रातृभाज्यं न च भारकारी, व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनं प्रधानम्। बालकेन्द्रस्य प्रथम लक्ष्यम् उपस्थापनम्, अभ्यासं, प्रयोगं, पुनः पुनः अभ्यासम् इति कुर्वन्ति चेत् बालः अद्य बालः स्वः नागरिकः। नागरिकः आदर्श नागरिकः भवेत् चेत्, देशभक्ति अभिवृद्धि भवेत् चेत् देशः सुरक्षितः भवति, संस्कृतिः सुरक्षितः भवति। अहम् अद्य ये विषये उपरि वक्तुम् अवकाशं प्रदत्त महिदर नागेश्वर महोदयम् अहं निज कृतज्ञतां ज्ञापयामि। दोषाः अनेकाः सन्ति। अहम् एक लघु
कार्यकर्ता अपि नास्ति। लघु व्यक्तिः संस्कृतभाषा राहित्यमस्ति न जानामि, किन्तु वक्तुं प्रयत्नं करोमि इति उद्देश्य अहम् अद्य ये सम्भाषणं कृतवान्। सर्व दोषान् निमित्तम् अहम् एव दोषी। मम इति उल्लङ्घनं क्षम्यताम्। सर्वे अपि नमस्कारः, धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। एकः विषयः, सर्वदा प्राचीनाः एव वदन्ति चेत् नूतनाः कदा आगच्छन्ति? अतः नूतनाः अपि अग्रे आगन्तव्यं, प्रयत्नः करणीयं। प्रथमवारं वा चिन्ता नास्ति, क्रमशः क्रमशः सामर्थ्यम् आगच्छति, परन्तु अग्रे आगन्तव्यं। तदर्थमेव अस्मिन् सप्ताहे नूतनानां कृते अवकाशः कल्पितः। सर्वे अत्यन्त उत्तमतया भाषणं कुर्वन्ति। स्वस्व मनसि किमस्ति तद् बहिरागतं, बहिः आगन्तुम् अवकाशः आवश्यकं किल? तदर्थमेव एतादृश साप्ताहिक 10 संस्कृतभारत्याः 7 दिनात्मक कार्यक्रमेषु एतादृशरूपेण नूतनानाम् आगत्य तेषाम् अभिप्रायं बहिः वक्तुम् एतद् अत्यन्त उत्तम कार्यक्रमः। तदर्थमेव अहं सर्वेषाम् पुरतः आगन्तुम् अहं लघु प्रयत्नं कृतवान्। अतः सर्वे अपि मम वचनं श्रुत्वा बहिरागत्य अग्रे आगत्य सम्यक्तया स्वस्व अनुभवाः उक्तवन्तः। महान् सन्तोषः। एतद् अत्यन्त आवश्यकम् इति मम आशा। एवं बहुविधजनाः नगरे अस्ति चेत् अनन्तरकाले वयम् अनेक कार्याणि कर्तुम् अवकाशाः सन्ति, परन्तु सामर्थ्यं बहिरागन्तव्यं। तदर्थम् एकः प्लाट्फार्म् इति वदन्ति, तद् आवश्यकं। तद् प्लाट्फार्म् अस्मिन् सप्ताहदिने एव आगतम्। तद् सप्ताहदिनं सर्वे उपयोगं कुर्वन्ति इति मम प्रार्थना। सर्वेरपि मम प्रार्थनाम् अङ्गीकृतवन्तः। महान् सन्तोषः। धन्यवादः। मूर्तिमहोदय, अनन्तरकार्यम्। अहं प्रभाकराज महोदयम् आह्वयामि। सूचना, प्रश्न उत्तरं यदि सन्देहान् भवेत् चेत् प्रश्नां करोति चेत् मैदर् नागेश्वरराव महोदयः अस्ति, मालकोण्डे महोदयः, पेरुमाळ् महोदयः सर्वे सन्ति। सन्देहनिवारणं कर्तुं शक्नुवन्ति। कृपया सन्देहनिवृत्त्यर्थं प्रश्नान् पृच्छतु। मम एका सूचना, प्रायः बालान् अपि योजयामः अत्र। ते अपि आगच्छन्ति, यत्किमपि वक्तुं शक्नुवन्ति चेत् कृपया चिन्तयन्तु। अद्यतनकार्ये एव एतस्मिन् सप्ताहे सप्ताहः प्रचलति खलु, अतः समयः अस्ति। यदि शक्यं तान् अपि योजयामः। लघुनाटकं वा
गीतं वा नो चेत् स्वानुभवं वा किमपि बालाः आगत्य वदन्ति चेत् सम्यक् भवति। सत्यं सत्यं चिन्तयामः अवश्यम्। मूर्तिमहोदय समापयतु। प्रभाकराज महोदयम् आह्वयामि शान्तिमन्त्रं वक्तुम्। अहं शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। धन्यवादः। सर्वेषां कृते धन्यवादाः। महोदय पुनः एकं चित्रं स्वीकुर्मः। चित्रं सर्वे वीडियो ऑन कुर्वन्तु। तत्र एतत् चित्रमेव अस्माकं वीडियो कृते अहं थंब्नेल एव स्थापयामि, तदर्थमेव। एकनिमेषम्। उत्तमं, सर्वे किञ्चित् हसन्तु। एकनिमेषम्, इतोपि एकनिमेषं, किञ्चित् हसन्तु, हसन्तः एव भवन्तु सर्वे। आं सम्यक् हसन्ति, उत्तमं, बहु उत्तमं। धन्यवादः। धन्यवादः। धन्यवादः महोदय। पुनः स्वस्थानकार्यक्रमे मिलामः।